कियत्पर्यन्तं ऋगयनादिभ्यः इति सूत्रम् अस्माभिः ह्यः पठितम् अण ऋगयनादिभ्यः इति तत्र किम् आसीत् तावत्पर्यन्तं वयं तद् व्याख्यानं तत् व्याख्यातव्यम् इत्यर्थे तत्र विषयः आरब्धः आसीत् औपनिषदः वैयाकरणः पर्यन्तं तदनन्तरं पुनः इदानीं प्रकरणं भिन्नं किञ्चित् प्रकरणं भिन्नं भवति परिवर्तनं भवति तत आगतः इति प्रकरणम् आरभते तत आगतः इत्यर्थे तस्मात् आगतः तस्मात् प्रदेशात् आगतः अथवा तस्मात् स्थानात् आगतः इत्याद्यर्थे अग्रिमप्रकरणं भवति किञ्चित् कानिचन सूत्राणि एवं तत आगतः इत्यर्थे चलति तस्मात् आगतः इत्यर्थे प्रत्ययाः भवन्ति तदेव तत आगतः इति उक्तं तत आगतः इति तस्य किं भवति शेषे तद्धिताः अनन्तरं ज्ञाप्रातिपदिकात् प्रत्ययः परश्च एतत् सर्वम् अत्रापि एतदस्ति किं वदामि तस्य तस्य अधिकाराः भवन्ति तर्हि तद आधारेण तद आगतः इति पञ्चमी विभक्ति तत इति पञ्चमी विभक्तिं सूचयति पञ्चम्यन्तशब्दात् इत्यर्थः ततः इत्युक्ते अत्र पञ्चमी विभक्तिं सूचयति सूचनार्थं ततः इति इत्युक्ते पञ्चमी विभक्त्यन्त शब्देभ्यः इत्यर्थः आगतः इत्युक्ते यदा ततः आगतः इत्यर्थे किं भवति आयाहुः इति पञ्चम्यन्तसमर्थेभ्यः शब्देभ्यः यथाविहितं प्रत्ययाः स्युः तद् औत्सर्गिक अण् तु अस्ति एव औत्सर्गिक अण् तु भवति एव अन्य अपवादप्रत्ययाः अपि भवन्ति तत्र ततः आगतः इत्यर्थे यदा उदाहरणाय सृघ्नः इति प्रदेशः सृघ्नाद् आगतः स्रौघ्नः इति रूपं भवति सृघ्नाद् आगतः स्रौघ्नः सृघ्नाद् आगतः स्रौघ्नः इति तत्र अयं पूर्वमपि आगतं रूपम् अस्ति इदं रूपम् अस्ति तेन कारणेन तत्र विवरणं करणीयं नास्ति सृघ्नो नाम कश्चन देशः तस्मात् आगतः इत्यर्थे स्रौघ्नः इति शब्दः भवति तत्र पुनः किमस्ति सृग्नशब्दात् अण् प्रत्ययः भवति अनेन सूत्रेण औत्सर्गिकः अण् प्रत्ययः सृग्न अण् आदिवृद्धि सृग्न इति रूपं भवति अग्रिममस्ति ठक् ठक् प्रत्ययविधायकं सूत्रं ठक् आयस्थानेभ्यः इति आयस्थानम् इत्युक्ते यतः आयः भवति आयस्थानम् इत्यस्य तदार्थः आयः इङ्कम् आयः इत्युक्ते आयव्यय इति वयं वदामः खलु आयव्यय इति आय इति इङ्कम् व्यय इति एक्स्पेण्डिचर् तर्हि आय इति तत्र किं भवति तत्र आयस्थानानि भवन्ति तत्र पश्यतु अत्र अस्ति हट्टादिषु स्वामिग्राह्यो भागः आयः यत्र हट्टादिषु व्यवसायादिकं यत्र भवति यत्र क्रयविक्रयादिकं भवति तत्र षष्ठांशः वा किमपि अस्ति स्वामिग्राह्यः इति भवति अर्थात् तत्र इदानीं वयं वदामः खलु यदा 10% 3% टैक्स् इति 2% टैक्स् इति तदेव पुरातनकालेपि तथा आसीत् तत्रापि स्वामिग्राह्यः भागः भवति कश्चन भागः भवति तत्र तद् वस्तुतः आयः इत्युच्यते तद् आय इन्कम् टैक्स् इति वयं वदामः खलु इन्कम् टैक्स् इति वदामः खलु इन्कम् टैक्स् सेल् टैक्स् इति वदामः खलु तद् यत्र भवति तदेव आयस्थानम् इति तद् यत्र तद् भागः आयः तत्र स यस्मिन् गृह्यते तद् आयस्थानम् आयः इत्युक्ते स्वामिग्राह्यः भागः इत्युक्ते टैक्स् आयः इत्युक्ते सः यस्मिन् गृह्यते तद् आयस्थानं यस्मिन् स्थाने तस्य ग्रहणं भवति तद् आयस्थानम् इत्युच्यते तस्य स्थानस्य नाम आयस्थानम् इत्युच्यते अर्थात् एवम् आयस्थानम् इत्युक्ते एकया दृष्ट्या किं वदामः वयं
यदा अत्र वदति खलु महाराष्ट्रे चुङ्गीनाका तदस्ति आयस्थानं सरलरूपेण प्रतिपादितम् अत्यन्तसुन्दरः शब्दः आम् तर्हि अस्तु तथा ठक आयस्थानेभ्यः इति तत्र तत आगत इत्यर्थे इति शेषः तद आगत इत्यर्थे इति शेषः इत्युक्ते तस्य आशयः कः भवति ततः आगतः इत्यर्थे किं भवति आयस्थानवाची प्रातिपदिकेभ्यः तत आगत इत्यर्थे किं भवति तत आगत इत्यर्थे ठक् प्रत्ययः भवति ठक् प्रत्ययः भवति ठक् ठक् प्रत्ययः भवति इति अर्थः ठक् आयस्थानेभ्यः इति उक्तं खलु ठक् प्रत्ययः भवति तर्हि ठक् प्रत्ययः भवति तस्य उदाहरणम् एकं दत्तमस्ति सूत्रार्थः स्पष्टः अस्ति आयस्थानम् आयस्थानात् आयस्थानेभ्यः आयस्थानवाचकेभ्यः प्रातिपदिकेभ्यः किं भवति तत आगत इत्यर्थे ठक् प्रत्ययः भवति पश्यतु शुल्कशाला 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 इति तदेव करेक्ट् चुङ्गीनाका शुल्कशाला शुल्कं गृह्णाति यत्र शुल्कशाला शुल्कशालायाः आगतः ततः आगतः इत्यर्थे शुल्कशालायाः आगतः इत्यर्थे ठक् प्रत्ययः भवति ठक् प्रत्ययस्य ककारः इत् ठक् प्रत्ययस्य ठ इत्यस्य इक आदेशः शुल्कशाला इक आदिवृद्धि शौल्कशाला इक यस्य इति आकारलोपः शौल्कशालिक इति रूपं भवति शौल्कशालिक इति रूपं भवति तत्र शौल्कशालिक इति रूपं भवति तदनन्तरं पुनः तर्हि शुल्कशालायाः आगतः शौल्कशालिकः तदनन्तरं पुनः शुण्डिकादिभ्यो अण् इति अग्रिमं सूत्रं शुण्डिकादिभ्यो अण् इति अग्रिमं सूत्रम् तत्र किमस्ति गणः अस्ति शुण्डिकादिगणः अस्ति शुण्डिकादिगणे ये शब्दाः पठिताः सन्ति तेभ्यः शब्देभ्यः किं भवति इति अण् प्रत्ययः भवति तद् आयस्थान ठक् पुनः छादीनाम् अपवादः इति उक्तम् अर्थात् पूर्वं किमस्ति तत्र औत्सर्गिकः अण् भवति औत्सर्गिक अण् यदा भवति तदनन्तरं पुनः किं भवति तत्र अन्य सूत्रैः किञ्चित् अपवादनियमाः तत्र उक्ताः सन्ति अर्थात् आयस्थान ठक छ आदीनां किं भवति अपवादः इति अर्थात् अन्येपि तत्र किं के प्रत्ययाः एतस्मिन् अर्थे भवन्ति छ प्रत्ययः भवति वुञ् प्रत्ययः भवति अन्य प्रत्ययः भवति ठक् प्रत्ययः भवति एतत् सर्वं भिन्न सूत्रैः भिन्न सन्दर्भेषु भवन्ति तर्हि तत् तेषां सर्वेषामपि प्रत्ययानाम् अपवादः एषः इति आयस्थान ठकश्चादीनां ठकः छादीनां च अपवादः इत्यर्थः अर्थात् आयस्थानार्थे पूर्वोक्त ठकः अग्रे यदा किञ्चित् एतत् छादीनां छ अस्ति वुञ् अस्ति अन्य अस्ति एतेषामपि अपवादः अस्ति एषः इति प्रत्ययः शुण्डिकादिभ्यो अण् इति शुण्डिकादि गणः भवति शुण्डिका कृकण कृपण स्थण्डिल उदपान उपल तीर्थ भूमि तृण पर्ण इति एतादृश शब्दाः तत्र शुण्डिकादिगणे भवन्ति शुण्डिका कृकण कृपण इत्यादि शब्दाः भवन्ति तत्र द्वित्रिशब्दाः तत्र दत्ताः सन्ति शुण्डिका इत्युक्ते किं भवति शुण्डिका इति यदा वयं किं वदामः शुण्डिका इत्यस्य
यदा इदानीन्तनकाले मध्यविभागः भवति खलु एक्सैस् इति शुण्डिका इत्युक्ते एक्सैस् विभागः मध्यविभागः ततः आगतः इत्यर्थे शुण्डिका आगतः इति तत्र मध्यविभागतः आगतं धनम् इत्यर्थे शुण्डिकायाः इति शुण्डिका इति तथा भवति शुण्डिकात् आगत इति शुण्डिकः इति अस्ति शुण्डिकादिगणे शुण्डिकः इति पुल्लिङ्गशब्दः शुण्डिकात् आगतः शुण्डिकात् आगतः शुण्डिकः इत्युक्ते एक्सैस् डिपार्ट्मेण्ट् मध्यविभागः ततः आगतः इत्यर्थे शुण्डिकशब्दात् पुनः अण् प्रत्ययः आदिवृद्धि श्रौघ्नः इव आदिवृद्धि भवति चेत् तत्र एवं सर्वं भवति पूर्वसूत्रविहित ठक् प्रत्ययस्य अपवादः एषः इति मनोरमा पूर्वसूत्रविहित ठक् अपवादः इति मनोरमाय तदनन्तरं पुनः कार्कण इति शब्दः कार्कण इति कृकणात् आगतः इति अस्ति तत्र तद् वस्तुतः कृकण इत्युक्ते एक पक्षिविशेषः अस्ति कृकणः इत्युक्ते कश्चन पक्षिविशेषः कृकणात् आगतः इति वदति कृकणशब्दस्य कृकणपक्षी तस्य तद् वस्तुतः एवं मृगयार्थम् उपयोगं करोति तस्य शिकारी तदा तादृशपक्षिविशेषः अस्ति कृकण इति तर्हि तस्मात् आगतः इत्यर्थे किं भवति कृकणात् आगतः इत्यर्थे कृकणशब्दात् आदिवृद्धि तत्र कृकणपर्णात् भारद्वाजे इति एकं सूत्रमस्ति कृकणपर्णात् भारद्वाजे इति एकं सूत्रमस्ति तत्र छप् प्रत्ययः विहितः अस्ति तस्य छप् प्रत्ययस्य अपवादः अस्ति एषः अण् प्रत्ययः कृकणपर्णात् भारद्वाजे इति छस्य अपवादः इति मनोरमा तत्र पश्यतु कृकणपर्णात् भारद्वाजे इति छस्य अपवादः एषः तथा आगत इत्यर्थे अत्र किं भवति अण् प्रत्ययः भवति आदिवृद्धि भवति कार्कण इति रूपं भवति कृकण इति कार्कण इति भवति तावदेव अस्ति अन्यः शब्दः अस्ति अन्यः शब्दः कः कार्कणः तैर्थः इति शब्दः अस्ति तैर्थः इत्युक्ते तीर्थादागतः इत्यर्थे तैर्थः इति शब्दः तैर्थः आदिवृद्धि ति इति भवति तस्य आदिवृद्धि भवति चेत् तै भवति तीर्थः आदिवृद्धौ तैर्थः इति रूपं भवति तर्हि पुनः अग्रे किं रूपमस्ति अग्रे औदपानः इति रूपमस्ति औदपानः इति शब्दः उदपानम् इत्युक्ते तत्र उदपानम् इत्युक्ते जलस्थानम् इत्यर्थः उदपानशब्दस्य जलस्थानम् इत्यर्थः तर्हि उदपानादागतः इत्युक्ते औदपानः इत्यर्थः उदपानं नाम जलस्थानम् इत्यर्थः एवम् अन्ये शब्दाः अस्मिन् गणे द्रष्टव्याः इत्यर्थः औदपानः इति शब्दः तत्र अग्रे गच्छामः वयं पुनः यदा शुण्डिकादिभ्यो अण् इति एतत् समाप्तम् अग्रे विद्यायोनिसम्बन्धेभ्यः वुञ् तत आगतः इति प्रकरणम् अनुवर्तते तत आगतः इति प्रकरणस्य तत्र अनुवर्तते अग्रे अनन्तरं शेषे तद्धिताः अनन्तरं ज्ञाप्रातिपदिकात् प्रत्ययः परश्च एते सर्वे तत्र भवन्ति तत आगतः शेषे तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च इति सर्वविषयाः तत्रापि अनुवर्तन्ते सूत्रस्य एवमस्ति अर्थः तत्र विद्यासम्बन्धः इति किं भवति विद्यासम्बन्धः इत्युक्ते अध्ययनसम्बन्धः
अनन्तरं जन्मसम्बन्धः इति विद्यायोनिसम्बन्धः इत्यर्थः। विद्यासम्बन्धः इति यदा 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 उपाध्यायः इत्यादि शब्दाः भवन्ति, एते सर्वे विद्यासम्बन्धसूचकाः शब्दाः। शिक्षकः अथवा उपाध्यायः इत्यादि शब्दाः विद्यासम्बन्धं दर्शयति। पिता पितामहः माता मातामहः इत्यादि शब्दाः योनिसम्बन्धं दर्शयति, जन्मसम्बन्धं दर्शयति। तर्हि एवं विद्यासम्बन्धः, तदनन्तरं पुनः यदा वंशसम्बन्धः च, यत्र पञ्चम्यन्त विद्यासम्बन्धवाचकेभ्यः तथा उत्पत्तिसूचक अथवा वंशसूचक प्रातिपदिकेभ्यः इति द्विधा भवति। किं किमस्ति? पञ्चम्यन्तशब्देभ्यः कीदृश विद्यासम्बन्धवाचकेभ्यः शब्देभ्यः इति एकम्। अपरं तु किमस्ति? अपरं तु उत्पत्तिसम्बन्धवाचकेभ्यः अथवा वंशसम्बन्धवाचकेभ्यः किं भवति? वाचकेभ्यः तत आगतः इत्यर्थे वुञ् प्रत्ययः भवति। वुञ् प्रत्ययः भवति इत्यर्थः। वुञ् प्रत्ययः भवति इति आशयः। तत्र प्रथमम् उदाहरणमस्ति। वुञ् प्रत्ययस्य अक आदेशः भवति युवोरनाकौ इति सूत्रं स्मरतु। युवोरनाकौ अक आदेशः भवति। विद्यायोनिसम्बन्धेभ्यः वुञ् इति सूत्रं। विद्यायोनिसम्बन्धेभ्यः वुञ् इति अस्ति। उपाध्यायशब्दात् उपाध्यायाद् आगतः इति। उपाध्यायः इति गुरुः आचार्यः, उपाध्यायाद् आगतः इत्यर्थे कः शब्दः? औपाध्यायकः इति शब्दः। औपाध्यायकः इति शब्दः। औपाध्यायकः इति शब्दः भवति। उपाध्याय इति शब्दात् आगत इत्यर्थे वुञ् प्रत्ययः अनेन सूत्रेण। उपाध्याय वु इत्यस्य स्थाने अक आदेशः। उपाध्याय अक आदिवृद्धि औपाध्याय अक यस्यति च इति अकारलोपे औपाध्याय अक औपाध्यायक इति रूपं भवति। इति विद्यासम्बन्धस्य एकम् उदाहरणम्। योनिसम्बन्धस्य अपरम् उदाहरणं तत्र पैतामहकः। पितामहाद् आगतः इत्यर्थे पितामहादि आगतः। पैतामहकः मातामहकः इत्यादि रूपाणि भवन्ति तत्र। पितामहाद् आगतः इत्यर्थे वुञ् प्रत्ययः। पितामह वु आदिवृद्धि पैतामह वु इत्यस्य अक आदेशः तर्हि पैतामहक इति भवति। यस्य इति च इति अकारलोपः इत्यादिकं भवति। तदनन्तरं तत्र एवं रूपं भवति, पैतामहक इति भवति। तथा पुनः अग्रे किमस्ति? उदाहरणद्वयमस्ति। ऋतष्ठञ् इति अग्रिमं सूत्रम्। ऋतष्ठञ् इति अग्रिमं सूत्रमस्ति। ऋतः ऋकारान्तशब्दः भवति। ऋतः इत्युक्ते ऋकारान्तात् प्रातिपदिकात् इत्यर्थः। पञ्चमी ततः आगतः इत्यर्थे ऋतः ठञ् विद्यायोनिसम्बन्धेभ्यः इति अत्र अनुवर्तते। ततः आगतः इत्यपि अत्र अनुवर्तते। विद्यायोनिसम्बन्धेभ्यः इति अत्र पुनः अनुवृत्तिः भवति। ततः आगतः इति शेषे तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च एते सर्वे अत्र अधिकाराः। ऋतः इत्युक्ते ऋतः इति शब्दस्य कः अर्थः भवति? ऋतः इत्युक्ते ऋकारान्तप्रातिपदिकेभ्यः इति अर्थः भवति। ऋतः इति ऋकारान्तप्रातिपदिकेभ्यः। पञ्चम्यर्थे विद्या तथा योनिसम्बन्धवाची ऋकारान्तप्रातिपदिकेभ्यः आगत इत्यर्थे ठञ् प्रत्ययः स्यात् इति सूत्रार्थः।
सूत्रार्थः अत्र नास्ति, तत्र अस्माभिः सूत्रार्थस्य कल्पना करणीया, कारणं सरलमस्ति इति कृत्वा। रुदन्तात् अत्र मनोरमायाम् अस्ति, रुदन्तात् विद्यायोनिसम्बन्धवाचिनः इत्यर्थः। रुदन्तात् विद्यायोनिवाचिसम्बन्धवाचिनः इति तत्र अर्थः। वाचिनः तत्र किं भवति, आगत इत्यर्थे ठञ् प्रत्ययः भवति इति, तथा आगत इत्येव। तत्र उदाहरणं स्पष्टमस्ति, तत्र अर्थः स्पष्टः अस्ति। विद्यासम्बन्धवाची योनिसम्बन्धवाची ऋकारान्त प्रातिपदिकेभ्यः तत आगत इत्यर्थे ठञ् प्रत्ययः भवति इति आशयः। तत्र किमस्ति, तदर्थं तत्र हौतृकं भ्रातृकम् इति, यदा यदा विद्यासम्बन्धे हौतृकम् इति उदाहरणं दत्तं, योनिसम्बन्धे भ्रातृकम् इति उदाहरणं दत्तमस्ति। तत्र तत्र हौतृकम् इति शब्दं पश्यामः वयं। होता इति, होतापि एकया दृष्ट्या विद्यासम्बन्धः एव। होतुः आगतम् इति, होतुः आगतम् इत्यर्थे ठञ् प्रत्ययः भवति। होता होतृ शब्दः, मूलशब्दः होतृ। होतृ ठञ्, तत्र ऋकारान्त शब्दः अस्ति इति कृत्वा इसुसुप्कान्तात् कः इति सूत्रेण क प्रत्ययः, क आदेशः भवति। ठ इत्यस्य स्थाने, ठ इत्यस्य स्थाने क भवति। इसुसुप्कान्तात् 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 क इति क भवति। क भवति चेत् किं भवति, होतृ क इति भवति। होतृ क आदिवृद्धि, ठञ् अस्ति खलु, नित् आदिवृद्धि, तर्हि हौतृक इति भवति। हौतृक इति तत्र रूपं भवति। पुनः किमस्ति, भ्रातृकमिति अस्ति, समानं, तत्र किमपि नास्ति विशेष। यथा पूर्वं भ्रातृकम् इत्यपि करणीयं तावत्। भ्रातृशब्दः, भ्रातृशब्दात् ठञ् प्रत्ययः भवति। ठञ् प्रत्ययः भवति चेत् एवमेव पूर्ववत् प्रक्रियाः अत्रापि भवन्ति। अग्रिमं सूत्रमस्ति पितुः यच्च, पितुर्यच्च इति सूत्रं। पितुः यत् च, चकारबलेन, चकारग्रहणेन ठञ् प्रत्ययः अपि भवति। चकारबलेन ठञ् प्रत्ययः अपि भवति इति अर्थः। तत्र पितृशब्दात् किं किं भवति, यत् प्रत्ययः अपि भवति, ठञ् प्रत्ययः अपि भवति। तेन रूपद्वयं, पैतृकम् इति रूपमस्ति। पैतृकम् इति वयं प्रसिद्धं रूपमस्ति, पैतृकम् इति। पित्र्यम् इत्यपि रूपं भवति। यत् प्रत्ययः भवति चेत् पित्र्यं भवति, ठञ् प्रत्ययः भवति चेत् पैतृकम् इति ठञ् अक आदे क प्रत्ययः भवति, आदेशः भवति। तत्र किमस्ति, पितुः यत् च ठञ् इति अनुवर्तते, तत आगत इति भवति। अन्य सर्वं पूर्ववत्, शेषे तद्धिताः इत्यादिकं पूर्ववत् भवति। पितुः यत् च, पञ्चमी समर्थ, पितृशब्दात् आगत इत्यर्थे यत् तथा ठञ् प्रत्ययौ, ठञ् प्रत्ययः च स्यात्। पंचमी समर्थ पितृशब्दात्, पंचमी समर्थ पितृशब्दात् यत् प्रत्ययः आगत इत्यर्थे आगत इत्यर्थे यत् प्रत्ययः ठञ् प्रत्ययः च स्यात्। रीङ् ऋतः इति अत्र प्रक्रिया दर्शयति। रीङ् ऋतः इति एकं सूत्रमस्ति। रीङ् ऋतः इति सूत्रं पूर्वम् आगतमस्ति। रीङ् ऋतः इति सूत्रेण किं भवति, तत्र पितृशब्दः पितुः आगतम् इत्यर्थे, पितुः आगतम् इत्यर्थे
पितृशब्दः पितृशब्दात् यत् प्रत्ययः तत्र किं भवति रुदन्तशब्दस्य ऋकारान्तशब्दः अस्ति इति कृत्वा तत्र किं भवति रीङ् इति आगमः तत्र भवति रीङ् रीङ् आदेश न आदेशः भवति खलु रीङ्कृतः इति आदेशः वा आगमः रीङ् रीङ् आगमः भवति आदेशः रू इत्यर्थ री आगमः भवति प्रायशः आगमः भवति न रू इत्यस्य स्थाने री आगच्छति आगमः भवति आगमः भवति नहीं आगमः न भवति आदेशः भवति आदेशः भवति नित्य आगमः नास्ति सो किं भवति री इति भवति ङकारस्य इत्लोपः भवति री री इति तिष्ठति न तत्र किं तिष्ठति इति स्पष्टमस्ति ऋकारस्य स्थाने भवति तर्हि पित् सत्यं सत्यम् आदेशः पित् ऋकारस्य स्थाने रीङ् भवति ऋकारस्य स्थाने रीङ् भवति चेत् किं भवति रीङ्ऋतः सत्यं तर्हि पित् पित् अनन्तरं री पित् री अनन्तरं या पित् पित्र्या इति भवति यस्य इको एणचिति अनादेशस्य पित्र्य इति रूपं भवति पित्र्य न पितृ पितृ ई पित्री या एणादेशः न पितृ ई पित्री या यस्येति चेत् इकारलोपः पित्र्य इत्यर्थः पित्र्य एक यकारः अस्ति खलु यकारद्वयं नास्ति एव पितृ पितृ पित्री या यस्येति च इति ईकारस्य लोपः तर्हि पितृ या पित्र्य पित्र्यमिति रूपम् पैतृकम् इति तत्र किमस्ति पैतृकम् इत्यस्य पैतृकम् इत्यस्य भवन्तः जानन्ति तद् इदानीं पूर्वं यदा अस्माभिः कृतं तदेव भवति पितृ अक पितृ अक पितृ शब्दः पितृठ आदिवृद्धि पैतृठ सुसुत्कान्तात् कः का इति भवति पैतृक पैतृकम् इति रूपम् अस्तु तत् पूर्वोक्तं यथा तथा प्रकारेण एकं सूत्रं द्रष्टव्यमासीत् मम ह्यः अत्र संकाङ्कलक्षणेषु अन्यनिञाम अण इति तत्र एकं सूत्रमस्ति तत्र संकाङ्कलक्षणेषु अन्यनिञामण इति तत्र अंकवत् गोत्राद् अंकवत् इति भवति इति उक्तम् तत्र अंकशब्दः उक्तः अस्ति संखाङ्कलक्षणेषु अन्यिञाम् अण् इति एकं सूत्रमस्ति तत्र तर्हि अंकवत् इति तत्र तस्मिन् सूत्रे अंकशब्दः दत्तः अस्ति तद्वदिति तद् सूत्रं यदा वयम् आगच्छामः तदा किञ्चित् एतत् किञ्चित् तेन सह पठामः अहम् इदानीं तत् सूत्रं पुनः तत्र गत्वा पुनः अंकवत् इति करणीयमिति अर्थात् अंकशब्दात् यः प्रत्ययः भवति तत् सूत्रम् इदानीं कुत्र समीपे अस्ति वा इति अहं न स्मरामि यः मम तावत् द्रष्टुं मम समयः न प्राप्तः इदानीम् अहमपि सम्यक् तस्य स्थानं न स्मरामि एनिवे अहं तत् सूत्रं यदा आगच्छति तदा तस्मिन् सन्दर्भे एतस्य वदामि केवलम् एतत् ज्ञातव्यं गोत्रशब्देभ्यः अंकवत् भवति अण् प्रत्ययः भवति चतुर्थ अध्याये तद् स्मरामि पुनः इदानीं मया तत् सर्वं द्रष्टव्यं मम फोन् मध्ये सर्वं अंगशब्दस्य ग्रहणम् अंकवत् भवति इति अधिदेशसूत्रमस्ति एतत् गोत्राद् अंकवत् इति तदा आगतः इत्यर्थे तद्धिताः ज्ञाप्रतिपदिकादि सर्वम् अत्रापि भवति
तत्र अङ्कवत् प्रत्ययविधि भवति इत्युक्ते सामान्यतः तत्र अण् प्रत्ययः भवति। अङ्कवत् प्रत्ययविधि भवति इति तत्र तस्मिन् सूत्रे संज्ञा अङ्क लक्षणेष्वन्य यञ् इञ् आम् इति यञिञाम् इति अर्थात् अणः इति संज्ञशब्दः अङ्कलक्षणेषु अन्य यञ् इञाम् अण् इति तत्र अण् प्रत्ययस्य अतिदेशः कृतः अस्ति। तद्वद् अत्रापि भवति इति तस्य आशयः। अङ्कशब्दवत् अत्रापि अङ्कवत् भवति इति अतिदेशः कृतः। तदा तस्मिन् विषये मयापि किञ्चित् द्रष्टव्यमस्ति। एनिवे अहं तत्र सामान्यम् एतद् विवरणं कृतवान्। एतस्य किञ्चित् विवरणम् अहं करिष्यामि अनन्तरम्। इदानीम् अहं तावदेव उक्त्वा अग्रे गच्छामि। अङ्कवत् इति अतिदेशसूत्रमस्ति। एतद् अतिदेशसूत्रमस्ति। तत्र अङ्कशब्दादि यथा प्रत्ययाः जाताः तदा अत्रापि करणीयम् इत्यर्थः। अर्थात् अण् प्रत्ययः भवति इति आशयः तस्य सामान्यः। भिदेभ्यः आगतं बैदं। भिद इति कश्चन गोत्रवाचकशब्दः। भिदेभ्यः इति बैदम् इति अस्ति। तत्र भिदेभ्यः आगतम् इत्यर्थे भिदशब्दात् तत्र बैदशब्दः भवति। तत्र वस्तुतः अन्य प्रत्ययः भवति। बिदादिभ्यो अन्य इति सूत्रमस्ति, भवन्तः स्मरन्ति न? बिदादिभ्यो अन्य इत्यर्थे अन्य प्रत्ययः भवति। परन्तु तदा आगत इति अर्थे अत्र किं भवति? संकाङ्कलक्षणेषु इति सूत्रे अण् प्रत्ययः उक्तः अस्ति। तेन कारणेन अत्र अण् इत्यस्य अतिदेशः भवति। अत्र अण् भवति इत्यर्थः। तत्र तस्य स्थाने अर्थात् तत्र बैदम् इति भवति। तेन किं भवति इत्युक्ते तेन लाभः कः इत्युक्ते एवं अण् प्रत्ययः एतस्य अतिदेशं करोति चेत् एतद् अण् इति अण् इति तत्र अतिदेशं करोति चेत् तत्र ठक् प्रत्ययः निवर्तितः भवति इति वदति। द्वज् ब्राह्मण ऋक् प्रथमाध्वर पुरश्चरणानाम् आख्यातात् ठक् इति सूत्रेण यत् द्वच् लक्षण ठक् प्रत्ययः न भवति इति तस्य एकः लाभः इति तद् तत्र उच्यते। एनिवे तस्मिन् विषये किञ्चित् अनन्तरं विवरणं करिष्यामि। तत्र किमस्ति? गार्गम् इति गर्ग तद् स्पष्टं। गर्गादागतं गर्गेभ्यः आगतम् इत्यर्थे गार्गं, दक्षेभ्यः आगतम् इत्यर्थे दाक्षं। तदनन्तरं पुनः किमस्ति? औपगवकम् इति। औपगवकम् इत्यत्र किं भवति? उपगवेभ्यः आगतम् इत्यर्थे तत्र वुञ् प्रत्ययः भवति। तत्र गोत्रचरणात् वुञ् इति औपगवकम् इति। सर्वमपि अण् इव द्रष्टव्यम् इति अस्ति। तत्र अणिव भवेत् सर्वम्, अङ्कवत् भवति इति। तस्य किञ्चित् विवरणं ममापि किञ्चित् तत्र द्रष्टव्यम् अस्ति। तत् सूत्रम् अनन्तरं किञ्चित् तस्य भाष्यमपि द्रष्टव्यं। कारणं किमर्थम् अत्र अङ्गशब्दस्य ग्रहणं कृत्वा कृतम् इति विषये मम इदानीम् अहमपि तदा पठितवान्। इदानीं तावत् स्मरणं किञ्चित् महाभाष्यं दृष्ट्वा पुनः यदा अन्यग्रन्थान् दृष्ट्वा वद। सूत्राणि तु एतत्तु स्पष्टमस्ति, उदाहरणानि तु स्पष्टानि सन्ति। अन्यद् विवरणं किञ्चित् करिष्यामि। नञः शुचीश्वर क्षेत्रज्ञ कुशल निपुणानाम् इति अग्रिमं सूत्रम्। तत्र सूत्रं किमस्ति? नञः शुचीश्वर क्षेत्रज्ञ कुशल निपुणानाम् इति। नञः परेषाम् इत्यस्ति। अर्थात् नञ् पूर्वं तदनन्तरं यदा शुचीश्वर क्षेत्रज्ञ कुशल निपुण एतेभ्यः शब्देभ्यः पूर्वं नञ् भवति। नञ् समासः यत्र भवति तत्र यदा यदा किं वदामः तस्य अशुचीश्वर इत्यादि शब्दाः भवति। अकौशलम् इति इत्यादि रूपाणि भवन्ति। अत्र सर्वेभ्यः ये शब्दाः अत्र सन्ति तेषां सर्वेषामपि शब्दानां पूर्वं यदि नञ् भवति तदेव नञः इति। नञः परेषां शुच्यादिपञ्जानाम् आदेः अचः किं भवति? वृद्धिः। पूर्वपदस्य तु किं भवति? पूर्वपदस्य तु वा इति। निदादौ परे, निदादौ प्रत्यये परे इत्यर्थ। नञ् उत्तरवर्ती, शुचि
ईश्वर तत्र शब्दद्वयं शुचीश्वर इति न शुचि ईश्वर क्षेत्रज्ञ कुशल तथा निपुण पञ्चशब्दाः भवन्ति तत्र न शुचि ईश्वर क्षेत्रज्ञ कुशल पञ्चशब्दाः भवन्ति तदेव पञ्चानाम् इति उक्तं शुचि ईश्वर क्षेत्रज्ञ कुशल निपुण एतेभ्यः शब्देभ्यः किं भवति शब्दं प्रथम अच् यदा नित्त प्रत्ययः कित् प्रत्ययः अपि भवति चेत् नित्यवृद्धिः भवति तस्य अर्थात् एतेषां शब्दानां नित्यवृद्धिः भवति पूर्वपदस्य तु विकल्पेन वृद्धिः भवति पूर्वपदम् इत्युक्ते तत्र अ भवति खलु अर्थात् नञ् यः वर्णः अकारः भवति तस्य तु विकल्पेन वृद्धिः भवति तेन कारणेन अ इत्यपि रूपं भवति आ इत्यपि रूपं भवति आरम्भे अनन्तरम् अन्येषां शुचि इति शौची भवति ईश्वर इति ऐश्वर भवति क्षेत्रज्ञ इति क्षेत्रज्ञ भवति कुशल इति कौ भवति नि इति नै भवति एतत् तु नित्यं भवति प्रथमवर्णः प्रथमस्य पदस्य किं भवति विकल्पेन भवति पूर्वस्य तु वा